We start the puja with Shanti Mantra. Shanti Mantras are the prayers for peace. They are generally recited at the beginning and end of religious rituals and discourses that we do. They are supposed to calm the mind of the reciter and the environment around him or her. Reciting Shanti Mantras is also believed to be removing any obstacles for the task being started. शान्तिमन्त्रास् आल्वेस् एण्ड् विद् सीक्रेट् सिलबल् ओम् the दरिपिटेशन्स् आफ़् द वर्ल्ड् शान्ति त्रैस् शान्ति मीन्स् पीस् ॐ भद्रं कर्णेभिः शृणुया मदेवाः भद्रं पश्येमा JATRAHA स्थिरैरङ्गैस्तुष्टुवागं सस्तनूभिः व्यसेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दा ओम शांति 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 नाउ वी आर गोइंग टू स्टार्ट द पूजा विधानम सो नॉर्मली वी प्रे लॉर्ड गणेश बिफोर स्टार्टिंग एनी रिचुअल एज ही इज नोन एज विघ्नेश्वरा हू हेल्प्स एज इन ओवर्कमिंग द ऑब्स्टिकल्स दट आर् कॉस्ट सो वी आर गोइंग टू स्टार्ट दूजा विथ गणेशति गुरव सर्वोकाशेगिनाध्यामूर्त नम विनायक गुरुं भानु ब्रह्म विष्णु महेश्वरा सरस्वतीं प्रणं सर्वकार्यार्थसिद्धये अभीप्सितार्धसिद्ध्यर्थं पूजितो यः सुरैरपि तस्मै गणाधिपतये नमः नौ वी आर् गोयिङ्ग् टु डु आचमनम् आचमनम् इस् वन् आफ़् द मोस्ट् इम्पार्टेण्ट् रिचुवल्स् इन् द हिन्दू ट्रेडिशन् It is a purification ritual that is believed to cure all physical and mental illness. And this is performed in the beginning of all Vedic pujas. So, what we are going to do here is pour some water into your cupped palm and sip it thrice while saying the three mantras. Oh. Narayana Yesvaha Om Madhava yesvaha. Now we are going to do Prakshalana. Pour a spoon of water onto your right palm and let it pass through your fingers onto the plate. And now we are going to follow it by.

ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ सङ्कर्षणाय नमः वासुदेवाय नमः ॐ प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः ॐ अदोक्षजाय नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ जनार्दनाय नमः ॐ उपेन्द्राय नमः ओम हरये नमः ओम श्री कृष्ण परब्रह्मणे नमः नाउ वी आर मूविंग टू प्राणायाम प्राणायाम इज नोन एज ब्रीतिंग टेक्निक इन योगा वायल डूइंग पूजा वी आ गायत्री मंत्र टू कंट्रोल आवर ब्रेथ गायत्री मंत्र इज अ प्रेयर डेडिकेटेड टू इल्यूमिनेटिंग आवर इंटेलेक्ट

ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरे एन्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ॐ आपो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्सुवरो मा उपत्ता दुरीतक्षय श्री परमेशीत्यर्ध नेक्स्ट ईज संकल्पम वाइल दिस सौंड डिशन फॉर अ जी पी एस दिन पर्पज ऑफ द संकल्पम ईज नॉट टू गिव डिरेक्शन फर् आर् होम टू देवस्र विश्लेस टू गॉड Though that too is part of it, but the mainly reason for this is for us to recognize that we are a tiny minuscule part of the universe. And we are going to reveal when and where is the puja being performed. Oh Subhabhyam Subhatiavo Sri Mahavishnu ragnaya प्रवर्तमानस्या शोभनमुहूर्ते आद्यब्राह्मणद्वितीयपरार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतकण्डे मेरोः दक्षिणदिग्भागे अस्मिन् पुण्यगृहे वर्तमाने व्यावहारिकचान्द्रमानेन प्लवनामसंवत्सरे दक्षिणायने हेमन्तऋतौ आश्वयुजमासे कृष्णपक्षे चतुर्दशीतिथौ गुरुवासरायुक्तायां शुभनक्षत्रशुभयोगशुभकर्ण एवङ्गुणविशेषणविशिष्टायां शुभतिदौ नौ विवील् अवर् पर्सनल् डीटेल्स् श्रीमान् श्रीमतः अनौन्स् is गोत्रं मैनीस् भारद्वाज स्वाम् सेङ्ग् भारत्वाज् गोत्रोद्भवस्य बट् यु अनौन्स् your ओन् गोत्रम् गोत्रोद्भवस्य योर नेम नामधेयस्य द नेम्स ऑफ योर फैमिली मेंबर्स सहकुटुंबानां क्षेम सिद्ध्यर्थं आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं इष्ट काम्यार्थ फल भूमंडले चराचरप्राणकोटीनां क्षेमसिद्ध्यर्धं श्रीलक्ष्मीप्रीत्यर्धं यावच्छक्तिध्यानवाहनादिषोडशोपचारपूजामहं करिष्ये पुट फ्लवर् एण्ड् डू नमस्कार रिङ्ग् द बेल् वैल् ऐ रिसैड् दिस् मन्त्र आगमार्थान्तु देवानां गमनार्थान्तु राक्षसां कुरु घण्टारवं तत्र देवताह्वानलाञ्छनम् आगमार्थान्तु देवानां गमनार्थान्तु राक्षसां कुरुघण्टारवं तत्र देवताह्वानलाञ्छनम् नौ इफ़् यु डिण्ट् लिट् द सेकेण्ड् ल्याम्प् यु केन् डू इट् नौ इफ़् यु आलरेडि लिट् बोत् दियास् जस्ट् पुट् सम् अक्षता नियर् टु द लेम्प् while I recite the mantra. Podipa Brahma Rupena Sarvesham Hridi Samstitaha Atastvam Stapayam Yadya Madagnanam Apakuru Now we are doing Kalasarchana. Touch the Kalasha. Kalasasya Vishnu Kante Rudra Mukhe Vishnu Kante Rudra Samashritaha मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्मृताः कुक्षौ तु सागरा सर्वे सप्तद्वीपावसुन्दरा ऋग्वेदोदयजुर्वेदा सामवेदो अथर्वणः अङ्गैश्च सहिता सर्वे कलसाम्बुसमाश्रिताः आयान्तु देवपूजार्थं दुरितक्षयकारकाः

आयान्तु श्रीमहागणपतिपूजार्थं मम दुरिदक्षयकारकः कलसोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवमात्मानञ्च करिष्ये निर्विघ्नतसिद्ध्यर्धं गणपतिपूजां करिष्ये नौ विर् गोयिङ्ग् टु स्टार्ट् विघ्नेश्वरपूजा गणाना आं त्वा गणपतिगिं हवामहे कविं कवीनाम् उपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नूतिभिः सीदसाधनं शुक्लां भरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये वक्रतुण्डमहाकाया कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा ॐ महागणाधिपतये नमः आफर् ए फ्लवर् टु लार्ड् गणेश ध्यायामि आवाहयामि पादयो padyam samarpayami offer some water to god hastayor argyam samarpayami you are going to offer water to god for washing hands so take some water akshata and a flower into your palm and put it near to the god मुखे आचमनीयं समर्पयामि ओफर् वाटर् टु गाड् नौ पूजा ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ गणाधिपाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ बालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ शपकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ महागणाधिपतये नमः षोडशनामपूजां समर्पयामि पाद्यं स्वीकुरु मद्दत्तं चरनाम्बुरुहद्वये युक्तं सुगन्धपुष्पाब्जमनिहेमनवाङ्कुरैः पाद्यं समर्पयामि स्प्रिङ्कल् सम् वाटर् अर्घ्यं हस्तद्वये दत्तं चन्दनोऽसीरवासितं यवदूर्वाङ्कुरयुतं पुष्परत्नान्वितं मुदा अर्घ्यं समर्पयामि वाटर् अक्षता एण्ड् अफ्लवर् आल्टुगेदर् आचं आचम्यतां तोयमिदं वस्त्रपूतं सुगन्धितम् आनीतं यमुना गङ्गातीथेभ्योतिप्रयत्नतः आचमनीयं समर्पयामि शुद्धाचमनीयं समर्पयामि वाटर् उद्वर्तनन्तवाङ्गेऽस्मिन् लेपयामि सुभक्तितः काश्मीरागरुकर्पूरा मृगनाभिविनिर्मितं स्नानार्थं जलमानीतं शीतमुष्णं यदा रुचिः स्नानं समर्पयामि वाटर् अगेन्

जङ्गे पूजयामि ॐ अजाय नमः जानुनी पूजयामि ॐ व्यापकाय नमः ऊरू पूजयामि ॐ स्वाय नमः कटिं पूजयामि ॐ पूजाय नमः नाभिं पूजयामि ॐ विश्वभृते नमः उदरं पूजयामि ॐ कृपावते नमः हृदयं पूजयामि ॐ विश्वधात्रे नमः स्तनौ पूजयामि ॐ चारुभूषाय नमः कण्ठं पूजयामि ॐ नानायुधाय नमः बाहून् पूजयामि ॐ सुमुखाय नमः मुखं पूजयामि पद्मनेत्राय नमः नेत्रे पूजयामि ॐ शुश्रुताय नमः कर्णौ पूजयामि ॐ भक्तप्रियाय नमः ललाटं पूजयामि ॐ सर्वेशाय नमः पूजयामि ॐ श्रीवराय नमः Sarvanyangani Pujayami. Now we are going to do astotram 108 Namas of Goddess while I recite these namas to Puja with flowers. For astotram, please follow the YouTube link I have provided. I will start from after Astotram. Now we are going to perform all the rituals starting from Dupam, Deepam. नैवेद्यं नीराजनम् आर्ति एक्सेट्रा लिट् दूप् स्टिक्स् वैल् ऐ रिसैड् दिस् मन्त्र धूपं नाना परिमलं यक्षकर्दममिश्रितं दशाङ्गद्रव्यसंयुक्तं मङ्गीकुरुमयार्पितं धूपं समर्पयामि దీపం కాంచన పాత్రస్థం నవగోృతాదితం అర్పయామి మహాద్వాన్త గజ పంచాస్య సన్నిబం దీపం సమర్పయామి పుచ్చ అక్షతలు ఆన్ దీపం నౌ బ్రేక్ ద కోకనట్ అండ్ ఆల్సో ఆఫర్ ద నైవేద్యం వాట్ ఎవర్ ద ఫుడ్ ఐటమ్స్ యూ ప్రిపేర్డ్ వీఆర్ గోయింగ్ టు ఆఫర్ ఫుడ్ టు గాడ్ नैवेद्यमन्नं सूपादि साकपक्वान्नसंयुतं स्वर्णपात्रस्थितं स्वादुभुक्ता त्वां तृप्तिमाप्नुहि नैवेद्यं समर्पयामि महानैवेद्यं समर्पयामि स्प्रिङ्कल् वाटर् आन् आल् द फुड् ऐटम्स् यू केप्ट् आन् द पूजा मण्डप् भूर्भुवस्सुवः तत्सवितुर्वरे एन्यं भर्गो देवस्य धीमहि दियो यो न प्रचोदयात् आत् ॐ आपो द्योतिरसोऽमृतं ब्रह्मभूर्भुवस्सु ओम ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा

To your right palm, hold it. Mantra Pushpanjalim Puja Nunat Puranam Dada Mitantra Paurana Mantro Charanapurvakam Mantra Pushpam Samarpayami offer the flower to God. Now stand up and do Pradakshana for three times while I am reciting the mantra. यानि कानि च पापानि जन्मान्तरकृतानि च तानि तानि विनश्यन्तु प्रदक्षिणपदे पदे, पदे। नमस्करोम्यहं भक्त्या नत भक्त्यार्तिभञ्जना कुरु मे सफलं जन्मा करुणा वरुणालया अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षो जनार्धना आत्म्रदक्षिण नमस्कारा समर्पयामी नमस्कार नाउ वी आर् गोइंग टू डू आरती गेट द स्टफ रेडी योर लिट इट या गिव आई एम रिसाइटिंग द मंत्रास् मङ्गलं सुमुखो देवा मङ्गलम् आकुवाहना मङ्गलं विघ्नराजाय मङ्गलं स्कन्दपूर्वजा ॐ मङ्गलं सद्गुरोभ्योऽस्तु तद्गुरोभ्योऽस्तु मङ्गलम् आत्मस्सर्वगुरुभ्योऽस्तु नित्यश्रीर्नित्यमङ्गलम् ॐ मङ्गलं वेदवेद्याया मेघश्यामलमूर्तये ॐ सां मोहनरूपाय पुण्यश्लोकाय मङ्गलम् ॐ मङ्गलं भगवान् विष्णो मङ्गलं मधुसूदना मङ्गलं पुण्डरीकाक्षा मङ्गलं गरुडध्वजा ॐ नित्याय निरवध्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम् मङ्गलं भगवान् शम्भो मङ्गलं वृषभध्वजा मङ्गलं पार्वतीनादा मङ्गलं भक्तवत्सला ॐ सर्वमङ्गलमाङ्गल्ये शिवे शरण्ये त्र्यम्बिके देवी नारायणि नमोऽस्तु ते ॐ शान्ति शान्ति shantihi before we conclude the puja there is one more ritual left which is mantra pushpam if you know mantra pushpam you can chant it but in the interest of time i'm chanting an alternate mantra to mantra pushpam take flowers distribute to everyone who is sitting near the puja mandap everyone hold the flower in your right palm अंटल ई कंप्लीट देशन आफ्टर ई फिशी वी आर गोइंगू ऑफर द्लवर टू गाड ओ नजा मे गोपाया अमृतवाय जीवसे ए जाता जनिष्यमच अमृते सत्य प्रतिष्ठिता अथर्वि मे गोपाया रसमन्नमि आयुषे अदप्दायोऽसीतनो अविशं नः पितुं कृणु सर्गस्य पशून्मे गोपाया द्विपादो ये चतुष्पदः अष्टा यैहाग्ने ये चैकसफा आसुगाः सप्रदस्थभामे गोपाया ये च सभ्या आ सभासदः तानिन्द्रियावतः कुरु सर्वमायुरुपाशताम् अहे बुद्ध्नियमन्त्रं मे गोपाय यमृशस्त्रैविदा विदुः ऋचः सामानियजुगंषी सा हि श्रीरमृता ॐ न्ति शान्तिः नौ वि आर् गोयिङ्ग् टु the द पूजा वित् द शान्तिमन्त्र अगेन् ॐ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम् लोका समस्ता सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवीशस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणा सन्तु निर्भयाः अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधनाः सन्तु जीवन्तु शरदां शतम् ॐ शान्ति शान्ति शान्तिः